नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। स्तोश्चुनाश्चुः ष्टुनाष्टुः न पदान्ताट्टोरनां तोषि शात् यरोनुनासिकेऽनुनासिको वा अचोरहाभ्यां द्वे अनचि च नादिन्याक्रोशे पुत्रस्य शरोचि त्रिप्रभृतिषु शाकटायनस्य सर्वत्र शाकल्यस्य दीर्घादाचार्याणां झलाञ्जश्झषि अभ्यासे चर्च खरि च वावसाने अणोप्रगृह्यस्यानुनासिकः अनुस्वारस्य ययि परसवर्णः वा पदान्तस्य तोर्लि उदस्थास्तम्भोः पूर्वस्य झयोऽन्यतरस्यां षष्ठोटि हलोऽयमाञ्यमिलोपः झरोझरि सवर्णे उदात्तादनुदात्तस्य स्वरितः नोदात्तस्वरितोदयमगार्ग्यकाश्यपगालवानाम् अ अ लघुसिद्धान्तकौमुद्याः हल् सन्धिप्रकरणे अस्माभिः सन्धित्रयम् अधीतम्। जष्ट्वसन्धिः, चर्त्वसन्धिः तथा श्चुत्वसन्धिः इति। जष्ट्वसन्धेः सूत्रमस्ति झलाञ्जशोन्ते इति। झलां पदान्ते जश् आदेशः भवति इति सूत्रार्थः। अग्रे विद्यमानस्य वर्णस्य अपेक्षा नास्ति जष्ट्वसन्धेः। पदान्ते झल् वर्णः विद्यते चेत् तस्य स्थाने जश् वर्णः आदेशः भवति। खरि च इति चर्त्वसन्धेः सूत्रं। खरि परे झलां चर् आदेशः भवति इति सूत्रार्थः। वर्गस्य प्रथमवर्णः सामान्यतः तत्र आदेशरूपेण भवति। वावसाने इति अपरमपि सूत्रमस्ति चर्त्वस्य। तत्तु अग्रे कोऽपि वर्णः नास्ति चेत् विरामः यत्र अस्ति तत्रैव तस्य प्रसक्तिः। संहितायाम् अग्रे खर्वर्णः अस्ति चेदेव चर्त्वं भवति। अतः चर्त्वसन्धेः सूत्रं तत्र खरि च इत्येव उच्यते। श्चुत्वसन्धिः गतवर्गे अधीतः। स्तोः श्चुनाश्चुः इति सूत्रं। सकारतवर्गयोः शकारचवर्गाभ्यां योगे शकारचवर्गौ स्तः इति सूत्रार्थः। तत्र तृतीया विभक्तिः श्चुना इत्यत्र उपयुज्यते। तेन पूर्वं वा परं वा स्तु सकारः अथवा तवर्गः तस्मात् परतः शकारः चवर्गो वा अस्ति चेत् तत्र श्चुत्वम् आदेशः भवति। अथवा पूर्वं स्तोः पूर्वं श्चु अस्ति चेत् तत्रापि श्चुत्वम् इत्युक्ते यत्र श्चु शकारः चवर्गो वा आदेशः तदेव श्चुत्वम् इत्युच्यते। अतः तृतीयार्थः योगः सम्बन्धः। पूर्वत्र वा परत्र वा सम्बन्धः अस्ति चेत् सन्धिः भवति इत्युच्यते। तत्र सकारस्य शकारः तवर्गवर्णानां क्रमशः चवर्गवर्णाः आदेशाः भवन्ति। उदाहरणान्यपि दृष्टानि। तत्र एकं चित्रं तत्र गणे केनचित् प्रेषितमासीत्। तत्तु सम्यगस्ति इत्यतः तदेव दर्शयितुमिच्छामि। सूत्रे तृतीया उच्यते इत्यतः पूर्वं सकारः तवर्गः परतः शकारः अथवा चवर्गः भवति। तत्र चतुर्धा काम्बिनेशन् भवितुमर्हति। सकारः तस्मात् परः शकारः
सकारः स्थानी तस्मात् परः चवर्गः। अत्र संख्या अपि तया दत्ता अस्ति। एवं पूर्वं तवर्गः तस्मात् परः शकारः, पूर्वं तवर्गः तस्मात् परः चवर्गः इत्येवं चतुर्धा भवति। एतदेव वयं परावृत्य स्थापयामः चेत् पूर्वं शकारचवर्गौ ततः सकारतवर्गौ इत्यत्रापि चतुर्धा सम्भवन्ति, किन्तु सर्वत्रापि श्चुत्वसन्धिः न भवति। तदेव अत्र उदाहरणान्यपि दर्शितानि। आदौ चतुर्णाम् उदाहरणानि सन्ति। सकारः शकारः रामस्येते इत्यत्र सकारस्य शकारादेशे रामश्येते इति भवति। मनश्चञ्चलं सकारः चवर्गः, तत्रापि सकारस्य शकारादेशे मनश्चञ्चलम् इति भवति। पूर्वं तवर्गः भगवत् शक्तिः, तत्र सत्यं जष्ट्वं भवति ततः श्चुत्वम् इत्यादि सत्यं, किन्तु तवर्गस्य चवर्गादेशस्य उदाहरणम् इदं भवति भगवत् शक्तिः। अत्र जष्ट्वं ततः श्चुत्वं भवति तदस्ति, तथापि तवर्गस्य शकारे परे श्चुत्वं भवति, तवर्गस्य चवर्गे परे श्चुत्वं भवति सच्चित् इत्यत्र। एवम् अत्र चतुर्णामपि उदाहरणानि भवन्ति। यदा तु वयं विपर्ययं कुर्मः तत्र शकारात् सकारः, पूर्वं शकारः ततः सकारः अस्ति चेत् तत्र श्चुत्वात् पूर्वमेव, अत्र सूत्रसंख्या न दृश्यते, किन्तु व्रश्चभ्रस्ज इति सूत्रमस्ति 8 to 38। तत्र संख्या नष्टा, किन्तु झलां जशोन्ते इत्यतः प्रागेव तत्र अन्यः कश्चित् आदेशः भवति, अतः श्चुत्वस्य सम्भवः नास्ति। अत्र किं सूत्रम् इति इदानीमेव ज्ञातव्यं नास्ति, किन्तु सूत्रमस्ति। तेन सूत्रेण शकारस्य सकारे परे तत्र शकारस्य स्थाने शकारादेशः भवति, तदनन्तरम् अन्यानि कार्याणि भवन्ति। अतः यदा वयं स्तोश्चुनाश्चुः इति सूत्रं प्रति आगच्छामः तावता इदं अयं वर्णयोगः एव न भवति. So this combination will never survive till it reaches स्तोश्चुनाश्चुः. So there are other modifications which will happen before स्तोश्चुनाश्चुः. पूर्वं शकारः अनन्तरं तवर्गः अस्ति चेत् तत्र विशिष्य निषेधः अस्ति शात् इति। अतः तत्र शकारात् तवर्गे परे श्चुत्वं न भवति इति निषेधः अस्ति इत्यतः तत्र श्चुत्वं न भवति, तदेव शात् इति निषेधः। पूर्वं चवर्गः ततः सकारः अस्ति चेत् तत्रापि श्चुत्वं न भवति, यतोहि चवर्गवर्णः अस्ति चेत् झलि पदान्ते चोह्कुः इति सूत्रेण कुत्वं भवति, अतः तत्रापि श्चुत्वस्य प्रसक्तिः नास्ति। चवर्गात् तवर्गे परे तत्रापि विशिष्य यत्र नकारः अस्ति तत्रैव यज्ञः राज्ञा इत्यादिषु श्चुत्वस्य प्रसक्तिः भवति। एतद् उदाहरणं दृष्टम्. So there are 8 possible combinations which are given by the sutra, but the actual Shchutva Sandhi happens only in 5 combinations. For the remaining 3, for 1 there is a direct Nishedha, for 2 there are other sutras which will override, that is, which will take away that combination before we come to Shchutva. So that is the significance of, the order in the Tripadi. So for this to happen, that combination should survive till here, which does not happen in these. So it's a very good summary. Atra anyadapi vaktum ichchami. एतादृशं भवद्भिः विलिख्य अभ्यासः करणीयः, तदा एव मनसि सर्वं तिष्ठति. मया यावद्वा क्रियते, मया प्रायः भिन्नासु रीतिषु एतादृशं कर्तुं शक्यते, किन्तु
यदा भवद्भिः एवं विलिख्य अभ्यासः क्रियते तदा एव भवतां मनसि विषयः तिष्ठति सर्वेषां विषये all the charts and all these combinations. So as you are studying, you should make an attempt to put it down in writing on paper, say, and summarize it. Say, once we have studied all the Atsandhis, can you do a complete summary of the Atsandhi? As we go on studying Halsandhis, can you do a summary? So it is your own summary which will help you the most. You can take ideas from what is shown in class, from what others do and all that. Kintu yada bhavadbhihi vilikya abhyasah kriyate tada eva manasah spashtata bhavati. Okay. Sutra number, I told you, 8 to 38 is Vrashchabhrasja. So this one, the one number is cut. It is 8 to 38 before Jhalam Jashonti. अत्र केचन प्रश्नाः सन्ति प्रश्नानाम् अवकाशम् अन्ते दास्यामि यतोहि अद्यतन पाठः अस्ति आदौ अद्यतनपाठं समाप्य ततः अन्ते प्रश्नानाम् अवकाशः भविष्यति अद्य वयम् अग्रिमसन्धिं प्रविशामः ष्टुत्वसन्धिः ष्टुत्वं ष्टुत्वम् इति अत्यन्तं सदृशं भवति सो इट्स ऑलमोस्ट एक्साक्टली कॉम्प्लिमेंटरी टू ष्टुत्व ष्टुनाष्टुः इति सूत्रं पश्यामः चेत् अग्रिममेव सूत्रं स्तोष्टुनाश्चुः इति अष्टमाध्यायस्य चतुर्थपादे 40 सूत्रं ततः अग्रिममेव सूत्रमस्ति ष्टुनाष्टुः इति स्तोः इति अनुवर्तते ष्टुनाष्टुः इत्यतः अतः स्थानी स एव सकारः अथवा तवर्गः तस्य ष्टुना योगे ष्टुः भवति यदि स्तोष्टुनाष्टुः इति सूत्रम् अवगतं तर्हि अस्य सूत्रस्य अवगमनम् अत्यन्तं सरलं भवति सकारतवर्गयोः षकारटवर्गाभ्यां योगे षकारटवर्गौ स्तः स्तोः ष्टुना योगे ष्टुः स्यात् इति सारल्येन एव अर्थः दत्तः कौमुद्यां लघुकौमुद्यां समानं स्तु इत्यनेन सकारः तवर्गः गृह्यते ष्टु इत्यनेन षकारः टवर्गः मूर्धन्यषकारः टवर्गः अत्र अस्ति सर्वं समानं कॉपी पेस्ट एव मयापि कृतं समानमेव भवति अत्रापि तृतीयार्थः योगः भवति पूर्वं वा परं वा ष्टु षकारटवर्गौ यदि स्तः तर्हि सकारस्य स्थाने षकारः तवर्गवर्णानां स्थाने टवर्गवर्णाः आदेशरूपेण भवन्ति इति सूत्रस्य अर्थः उदाहरणं पश्यामः रामस् षष्ठः इत्यस्ति तत्र रामस् इत्यत्र सकारः स्तु इत्यस्मिन् अन्तर्भवति अग्रे षकारः अस्ति अत्र सकारस्य स्थाने षकारादेशः ष्टुत्वं भवति रामः षष्ठः इति भवति रामः षष्ठः षकारे परे सकारस्य स्थाने षकारादेशः कृतः रामः षष्ठः इति रूपं भवति इदानीं विपर्ययस्य उदाहरणं पश्यामः पूर्वं षकारः अस्ति ततः तवर्गः तकारः अस्ति स्तोः सकारतवर्गयोः ष्टुना योगे षकारेण योगे पूर्वं षकारः अस्ति ततः तकारः अस्ति चेत् अत्रापि ष्टुत्वं भवति पेष् इत्यत्र ष्टु अस्ति अग्रे तकारः अस्ति अस्य तकारस्य टकारादेशः भवति पेष्टा इति षकारात् परस्य अत्र निमित्तं पूर्वमस्ति पूर्वत्र निमित्तं परमासीत् पेष्टा एतत्तु अपदान्ते अस्ति पिष् धातुः तस्य तृच् इति प्रत्ययः यथा कर्ता भोक्ता इत्यादि
भवति एवं तृच् इति प्रत्ययः धातोः तृच् प्रत्यये तस्य प्रथमा विभक्तौ एवं भवति वस्तुतः सन्धिं यदा कुर्मः तत्र तृ पेष्ट्र इति प्रातिपदिकं भवति अत्र प्रथमा विभक्तौ एकवचने पेष्टा इति अस्ति इदम् एतादृशं पुनः अत्रापि यथा श्चुत्वसन्धौ अपदान्ते एव एवं रिवर्स् भवति एवम् अत्रापि अपदान्ते षकारात् टवर्गात् तवर्गे परे एतादृशं ष्टुत्वं भवति. So again you can work out the combinations. Here also there are other things. So अपदान्ते यत्र षकारः अथवा टवर्गः अस्ति अग्रे तवर्गः अस्ति तत्र एतादृशं ष्टुत्वं भवति. अन्यानि कानिचन उदाहरणानि पश्यामः. रामस् टीकते सकारः अस्ति अग्रे टवर्गः अस्ति चेत् सकारस्य ष्टुत्वं भवति रामः टीकते इति भवति. तद् टीका अत्र पुनः अस्माकं क्रमः सर्वदा स्मर्तव्यः. आदौ जष्ट्वं भवति तद् टीका तड् टीका अत्र दकारस्य ष्टुनाष्टुः इत्यनेन ष्टुत्वे डकारः भवति तड् टीका. इदानीं खरिच इत्यनेन चर्त्वे कृते तट् टीका तट् टीका. समानं बृहत् टीका इत्यस्ति चेत् बृहत् आदौ बृहद् टीका बृहड् टीका बृहट् टीका. समानः क्रमः अत्रापि यथा श्चुत्वे तथा ष्टुत्वे आदौ जष्ट्वं ष्टुत्वं चर्त्वं तत्रापि जष्ट्वं श्चुत्वं चर्त्वम् इत्येव क्रमः. चक्रिन् ढौकसे चक्रिण्ढौकसे चक्रिन् इति अत्र पुनः संबोधनं चक्रम् अस्य अस्ति इति चक्री चक्रिन् शब्दः. हे चक्रिन् ढौकसे ढौकृ गतौ इति धातुः गच्छसि इत्यर्थः. अत्र ढकारः अपेक्षितः इत्यतः अयं धातुः उपयुज्यते. ढौकते नाम गच्छति इत्यर्थः. चक्रिन् ढौकसे तत्र नकारस्य टवर्गे परे णकारादेशः भवति चक्रिण्ढौकसे इति रूपं भवति. हे चक्रिन् त्वं गच्छसि इत्यर्थः. इदानीं विपर्ययस्य अन्यदेकम् उदाहरणम्. ईड् धातुः अस्ति. ईडस्तुतौ इति धातुः बहुधा स्तोत्रेषु उपयुज्यते. गणाधीशमीशानसूनुं तम् ईडे ईडे नाम स्तौमि स्तोत्रं करोमि इत्यर्थः. एवं ईड् धातुः अस्ति तस्य लट्लकारे प्रथमपुरुषे एकवचने ते इति प्रत्ययः भवति. ईड् इति धातुः ते इति प्रत्ययः. अत्र टवर्गः अस्ति ततः परं तवर्गः अस्ति तत्र तकारस्य टकारः भवति. ईड् ते तकारस्य टकारः ष्टुत्वेन अस्य डकारस्य इदानीम् अयं खर् वर्णः अतः खरिच इत्यनेन चर्त्वे ईटे इति रूपं भवति. विरलमेव स्यात् यतोहि ईडे इत्येव सामान्यतः प्रयोगः ज्ञायते किन्तु अयमपि प्रयोगः अस्ति. ईटे ईडाते ईडते इति रूपं भवति. अतः ईड् ते इत्यत्र ष्टुत्वं पुनश्च चर्त्वम् अस्ति. ईटे इति. एवं च ष्टुनाष्टुः इति ष्टुत्व विधायकं सूत्रम्. यथा
चुत्वस्य शात् इति निषेधः आसीत्, एवमेव ष्टुत्वस्य अपि निषेधः अस्ति। वस्तुतः निषेधद्वयमस्ति ष्टुत्वस्य, न पदान्ताट्टोरणाम् इति तत्र प्रथमं ष्टुत्व निषेधसूत्रम्। क्रमम् एतावता यदि मौखिकाभ्यासः कृतः तर्हि आदौ वा क्रमः ज्ञातः स्यात्। स्तोश्चुनाश्चुः ष्टुनाष्टुः नपदान्ताट्टोरणां तोषि शात् इति पञ्चसूत्राणि सन्ति। ष्टुत्वं ष्टुत्वम् उक्त्वा तदनन्तरं निषेधाः उक्ताः सन्ति। तत्र ष्टुत्वनिषेधः अनेन सूत्रेण उच्यते। स्तोश्चुनाश्चुः ष्टुनाष्टुः न पदान्ताट्टोरणाम् इत्यस्ति। स्तोश्चुनाश्चुः इत्यतः स्तोः इति अनुवर्तते षष्ठी विभक्तिः। ष्टुः ष्टुनाष्टुः इत्यतः ष्टुः इति अनुवर्तते प्रथमा विभक्तिः। अत्र वचनं प्रथमा विभक्तौ एकवचनान्तं, so the 1.1 is missing, but you can always add it. न इति अव्ययम्, ष्टुः न, ष्टुत्वं न भवति। कस्य? सकारस्य तवर्गस्य। कदा न भवति इति चेत् पदान्तात् टोः इत्यस्ति। पदान्तात् टोः इति उभयमपि पञ्चमी विभक्तौ एकवचनान्तं। यथा शात् परस्य तवर्गस्य चुत्वं न भवति, एवमेव पदान्तात् टवर्गात् परस्य, पदान्ते टवर्गः अस्ति चेत् तस्मात् परस्य स्तोः ष्टुः न भवति इति सूत्रार्थः। अनाम् इति एकं पदमस्ति, अस्य विषये अग्रे किञ्चित् कालानन्तरं पश्यामः। अनाम् इति वस्तुतः अत्र विभक्तिः नास्ति अथवा प्रथमा विभक्तिः, वस्तुतः तत्र षष्ठी विभक्त्यर्थः अस्ति। अतः व्याख्यानम् आश्रित्य षष्ठ्यन्ततया विपरिणामः क्रियते। अनामः इति षष्ठी। अनामः स्तोः ष्टुः न स्यात् इति पदान्तात् टवर्गात् परस्य अनामः स्तोः ष्टुः न स्यात् इति सूत्रार्थः। अनामः इति इदानीं त्यजामः, अन्यत् सर्वम् अवगन्तुं प्रयत्नं कुर्मः। पदान्तात् टवर्गात् परस्य, स्पष्टं, पदान्ते कस्यचित् पदस्य अन्ते टवर्गवर्णः अस्ति चेत् तस्मात् परस्य स्तोः सकारस्य तवर्गस्य वा ष्टुत्वं न भवति। अस्माभिः यथा दृष्टं ष्टुत्वसन्धेः नियमे षकारः टवर्गः पूर्वमस्ति, ततः परं सकारः तवर्गः अस्ति चेत् ष्टुत्वं भवितुम् अर्हति। तत्र इदानीं निषेधः उच्यते। टवर्गस्य विषये एव, षकारस्य विषये नास्ति। पदान्तात् टोः, अयं टु टवर्गः पदान्ते अस्ति चेत् तस्मात् परस्य सकारस्य तवर्गस्य वा ष्टुत्वं न भवति इति निषेधः। उदाहरणं पश्यामः। शश सन्तः इत्यस्ति। शश शब्दः एतावता सुपरिचितः। षकारः अस्ति, झलाञ्जषोन्ते इत्यनेन डकारः भवति। इदानीं पदान्ते टवर्गः अस्ति, तस्मात् परः सकारः। ष्टुनाष्टुः इत्यनेन ष्टुत्वे प्राप्ते न पदान्तात् टोरणाम् इत्यनेन ष्टुत्वनिषेधः। वस्तुतः भवेत् अत्र, किन्तु न भवति। षट् सन्तः, किन्तु डकारस्य सकारे परे खरिच इत्यनेन चर्त्वं तु भवति। षट् सन्तः इति रूपम्। सन्तः इति बहुवचनं, सन् सन्तौ सन्तः, सज्जनाः इत्यर्थः। षड् सज्जनाः इत्यर्थः। तत्र षट् सन्तः इति भवति, ष्टुत्वं न भवति। टवर्गः अस्ति सकारस्य, किं भवति? यदि निषेधः नोच्यते तर्हि
अस्य निषेधस्य अभावे षट् शन्तः सकारस्य षकारः भवति चेत् एवम् असाधुरूपं स्यात्. Please note, this is all asadhu. These are not correct forms. I'm just telling you hypothetically. यदि एवं निषेधः नोच्यते तर्हि अत्रापि ष्टुत्वं भवति, सकारस्य षकारादेशः स्यात् इति आपत्तिः, किन्तु न भवति. किमर्थं? पदान्तात् टवर्गात् परस्य सकारस्य तवर्गस्य च ष्टुत्वं निषिध्यते. षट् सन्तः इत्येव रूपं भवति. एवमेव तवर्गः अस्ति चेत् षष् ते ते षट् जनाः इति कथनीयं. तत्र षष् ते इत्यस्ति. झलाञ्जशोन्ते इति षकारस्य डकारः भवति. तत्रापि तकारस्य यथा ईड् ते इत्यत्र ईट्टे इति कृतवन्तः, एवम् अत्रापि षट्टे इति कुर्मः वा इति चेत् न भवति. तकारस्य ष्टुत्वे प्राप्ते न पदान्तात् टोरनाम् इत्यनेन ष्टुत्वस्य निषेधः भवति. षट् ते खरिच इति डकारस्य टकारः षट् ते इत्येव रूपम्. यदि निषेधः नास्ति तर्हि षट्टे इति असाधु रूपं स्यात्. भाषायां तादृशं नोपयुज्यते. अतः महर्षिणा एवं निषेधः उक्तः. पदान्तात् टवर्गात् परस्य सकारस्य वा तवर्गस्य वा ष्टुत्वं न भवति इति. अत्र दलकृत्यम् उच्यते. पूर्वमपि मया प्रायः एत्येधत्युट्सु इति सूत्रे दलकृत्यस्य विषये उक्तम्. दलकृत्यम् इत्युक्ते किं? दलम् इत्युक्ते पेटल् इत्युच्यते. पुष्पस्य ये भागाः भवन्ति तेषां दलम् इति. सामान्यतः दलम् इत्युक्ते भागः इत्यर्थः. एकैकम् अंशं स्वीकृत्य, it is like you are dissecting a sutra and seeing if all the conditions are needed. What happens if you remove a particular this one? Say maybe those who are familiar with programming, they may know. Say for debugging or for testing, what they do is they comment or they inactivate a particular this one and see what happens to find out where the problem is. So it's a very similar technique which is used in the Shastra. So what happens if he doesn't say padantat? What happens if he doesn't say toho? So such an analysis is called dalakrityam. Shastre tatra bahutra sutreshu kriyate. लघुसिद्धान्तकौमुद्यां प्रवेशग्रन्थः इत्यतः सर्वत्र न क्रियते, किन्तु मध्ये मध्ये कदाचित् ट्रेलर् रूपेण प्रदर्श्यते कथं शास्त्रे चिन्तनं प्रचलति इति. प्रौढग्रन्थान् यदा पठामः बहूनां सूत्राणां विषये एवं, विशेष्य महाभाष्यं पश्यामः चेत् तत्र बहुषु सूत्रेषु एवमेव प्रथमः प्रश्नः, एषः शब्दः किमर्थम् उच्यते, अयं शब्दः सूत्रे किमर्थम् उच्यते इत्येवं क्रमेणैव चिन्तनं प्रचलति. इदानीम् अत्र पदान्तात् किम् ईट्टे इति वाक्यं लघुकौमुद्यां दृश्यते. कः अर्थः आदौ? पदान्तात् किम् इत्युक्ते किम्? अस्मिन् सूत्रे पदान्तात् इति विशिष्य किमर्थम् उच्यते? न टोरनाम् इत्येव उच्यते चेत् कः क्लेशः, कः अर्थः भवति? यदि अहं सूत्रे पदान्तात् इति पदं डिलीट करोमि, निष्कासयामि चेत् सूत्रं किं भवति? न टोः अनाम्. टोः टवर्गात् परस्य सकारस्य तवर्गस्य वा ष्टुत्वं न भवति इत्येव अर्थः भवति. तदा अयं ष्टुत्वनिषेधः पदान्ते अपि स्यात् अपदान्ते अपि स्यात् किल. पदान्तात् इति नियमं वयं निष्कासयामः चेत् पदान्ते अपि भवति अपदान्ते अपि भवति. तर्हि कः दोषः?
पूर्वमेव दृष्टमिदं पदम् ईटे इति पदं भाषायां प्रयुज्यते। ईड धातोः प्रथमा विभक्तौ एकवचने ईटे इति रूपम् अस्ति, किन्तु अत्रापि ष्टुत्वनिषेधः स्यात्। ईड ते तत्र ष्टुनाष्टुः इत्यनेन तकारस्य ष्टुत्वे कृते ईड टे ईटे इति रूपं सिद्धम्। यदि पदान्तात् इति नोच्यते, अत्र पदान्तत्वं नास्ति। ईड इति धातुः, ते इति प्रत्ययः। यदि पदान्तात् इति न वदामि तर्हि अत्रापि ष्टुत्वं कर्तुं न शक्नोमि। यथा षट् ते इति, एवं ईट् ते इति रूपं स्यात्। एतत् असाधुरूपं। भाषायां तु ईट्टे इति ष्टुत्वसहितम् एव रूपं प्रयुज्यते। अत एव पाणिनिना पदान्तात् टवर्गात् परस्यैव ष्टुत्वनिषेधः उक्तः। अपदान्ते निषेधः नास्ति। टवर्गात् परस्य तकारस्य सकारः अस्ति चेत् तस्य ष्टुत्वं भवति इत्यर्थः। एवं च पदान्तात् इति पदं सूत्रे अपेक्षितमस्ति, नो चेत् असाधुरूपं सिद्ध्यति. To explain it in English once, the question is, why does Panini specify padantat in the sutra? Padantat tavargat parasya štutvam na bhavati. So the sutra specifically says, if there is a tavarga at padanta, following it, if we have sakara or tavarga, there is no shtutva. That is what we saw in the examples of the sutra. So shatte is wrong. Shatte is the correct form. So if you ask me why there is no shtutva here, because the shtutva says tunashtuhu. There is takara and there is takara. Why can I not convert this takara to takara? Because there is padanta, there is tavarga, and the sutra says you cannot do a shtutva. Similarly, in shat santaha, you cannot convert this sakara to shakara. That is what the sutra says. Now the question is, why do we need to have that condition of padantat? Can we just generally say tavargat parasya stohu shtutvam na bhavati? If there is tavarga and after that there is sakara or tavarga, there is no shtutva. So if we make a nishedha like that, what is the problem? The problem is you will not be able to derive ite. Ite is a valid form. It is a sadhu rupa. The purpose of Vyakarana is to enable the derivation of all sadhu rupas. Ite is sadhu. If Panini does not say padantat, even here I would have to prevent shtutva, which would give me a wrong form. So to arrive at the right form, I need to restrict the shtutva nishedha to padanta. Padantat tavargat parasya tavargasya sakarasya va ष्टुत्वं न भवति इत्येव नियमः. अतः पदान्तात् इति पदं सूत्रे अपेक्ष्यते. अत्र अनुवृत्तिः स्वीकर्तुं शक्यते वा? नास्ति. See, anuvritti, it needs to be in context. Just now we said stoshchunashchuhu, which is not restricted to padanta. Padante api shchutvam bhavati, apadante api bhavati. Shtunashtuhu ityapi padante pi bhavati, apadante pi bhavati. Tatra niyamaha nasti. Atraiva padantat nishedhaha apekshate, ataha asmin sutre eva vaktavyam. पूर्वतनसूत्रमपि यदि पदान्ते एव उक्तमस्ति तर्हि एव अनुवृत्तिः स्वीकर्तुं शक्यते. We cannot take anuvrittis randomly. It has to be in the context. Okay. Then the next question he asks is toho kim? Padantat tavargat parasya ष्टुत्व निषेधः इति उक्तम्. पदान्तात् तर्हि कः अर्थः? पदान्तात् षकारात् परस्य ष्टुत्वं भवति इत्यर्थः. अत्र ष्टुत्वसन्धौ सम्भवद्वयमस्ति. There are two possibilities. You can have shakara plus stu
or you can have tavarga plus stu. ष्टुनायोगे ष्टुः भवति. तर्हि षकारः अस्ति चेदपि सकारतवर्गयोः ष्टुत्वं भवति, टवर्गः अस्ति चेदपि भवति. इदानीं सूत्रेण किमुक्तं? पदान्ते टवर्गः अस्ति चेत् ष्टुत्वं न भवति इति निषेधः कृतः. किमर्थं केवलं टवर्गः इत्थः? षकारः अस्ति चेत् ष्टुत्वं भवति वा इति चेत् भवति. पदान्ते षकारः अस्ति चेत् तस्मात् परस्य ष्टुत्वम् इष्यते. पदान्ते टवर्गः अस्ति चेत् तस्मात् परस्य ष्टुत्वं निषिध्यते. अत एव टोः इति उक्तम्. किम् उदाहरणं? यदि इष्यते तर्हि कुत्रापि भाषायाम् उदाहरणं प्रदर्शनीयं. तदेव सर्पिष्टमम् इति उक्तम्. तत्र सर्पिष् इति शब्दः तस्मात् तमप् इति प्रत्ययः अस्ति. तत्र सर्पिष्टमम् इति भवति. षकारः अस्ति, पदान्ते षकारः अस्ति, तस्मात् परस्य तकारस्य अत्र ष्टुत्वं भवति. यदि सूत्रे टोः इति नोच्यते, if the sutra doesn't say toho, न पदान्तात्. पदान्तात् टोः परस्य स्तोः ष्टुत्वं न भवति इति अर्थः स्यात्. तदा अत्र वयं ष्टुत्वं कर्तुं न शक्नुमः. अतः सर्पिष्टमम् इति असाधु रूपं स्यात्. वस्तुतः अत्र अन्यदपि किमपि भवितुम् अर्हति. भवतु. असाधु रूपं स्यात् इति सूत्रार्थः. अत्र तमप् इति प्रत्ययस्य तकारस्य ष्टुत्वम् इष्यते. तदर्थं सूत्रे विशिष्य टोः एव निषेधः उक्तः. षकारात् परस्य तवर्गस्य निषेधः नोक्तः. पदान्ते भवेत्, तवर्गः भवेत्, तदैव तस्मात् परस्य ष्टोः ष्टुत्वं न भवति इति निषेधः भवति. ओके. इदानीम् अन्तिमः भागः अस्मिन् सूत्रे अनाम् इत्यस्ति. किमिदम् अनाम्? न नाम् अनाम्. अनाम् इति नै समासः. It is a negation of a negation. ष्टुत्वं न भवति, अनामः स्तोः. So except the नाम ष्टुत्वं न भवति इत्यर्थः. अर्थात् नाम इत्यत्र ष्टुत्वं भवति इत्युच्यते. तत्रैव वार्तिककारेण अनाम् नवति नगरीणाम् इति वाच्यम् इति वार्तिकम् उच्यते. सूत्रकारेण किमुक्तं? न पदान्तात् टोरनाम् इति उक्तं. वार्तिककारः वदति केवलम् अनाम् इति अपूर्णम् अस्ति. So he is adding two more words to the sutra. Vartikakara is saying to napadanta tor anam navati nagarinam iti vaktavyam bhavati. So in addition to the nam, he is adding two more words, navati and nagari. Kaha arthaha? Padantat tavargat. तदेव पदान्ताट्टोः नाम नवति नगरी एतेषु त्रिषु परेषु ष्टुत्व निषेधः न भवति. Please understand, he is saying the štutva nishedha will apply for what? Padanta tavarga followed by sakara or tavarga, except in three cases. So he is excluding these three cases from štutva nishedha. štutva nishedha etesham trayanam vishaye na bhavati. इत्युक्ते कः अर्थः? ष्टुत्वं भवति इत्यर्थः. पदान्ते टवर्गः अस्ति, एतानि त्रीणि सन्ति चेत् तत्र ष्टुत्वं भवति.
they do not come into the bracket of štutva nishedha. Shtunashtuhu ityanena štutvam bhavati ityarthah. कानि एतानि त्रीणि नाम नवति नगरी इति सन्ति तत्र नाम इति वस्तुतः षष्ठी विभक्ति बहुवचन प्रत्ययः षष्ठी विभक्तौ बहुवचने तत्र वस्तुतः आम इति प्रत्ययः तत्र नकारस्य आगमः भवति आगमे कृते नाम इति भवति षष् नाम इत्यस्ति तत्र झलां जशोन्ते इत्यनेन षकारस्य डकारः भवति षड् नाम इत्यस्ति इदानीं यथा षड् ते सो कंपेयर इट विथ षड् ते तत्र किं कृतवन्तः षड् ते इति स्थिते नपदान्ताट्टोः इत्यनेन ष्टुत्व निषेधः कृतः तदा षट् ते इत्येव रूपमासीत् समानमस्ति अत्रापि पदान्ते टवर्गः अस्ति ततः परं तवर्गवर्णः अस्ति ष्टुत्व निषेधे प्राप्ते अनाम नामः विषये ष्टुत्व निषेधः नास्ति इति उक्तत्वात् अत्र ष्टुनाष्टुः इत्यनेन ष्टुत्वं भवति तत्र नाम नकारस्य स्थाने नकारः भवति नकारस्य नकारः ष्टुनाष्टुः इत्यनेन अत्र वस्तुतः अग्रे इतोपि अस्माभिः सूत्रं न दृष्टं यरोनुनासिके अनुनासिको वा इति अग्रे सूत्रमस्ति तत्र प्रत्यये भाषायां नित्यम् इति वार्तिकमस्ति वस्तुतः अत्र वार्तिकमेव लेखनीयं डकारस्य स्थाने नकारः आदेशः भवति षण्णाम् इति रूपं भवति षष् शब्दस्य षष्ठी विभक्तौ बहुवचने षण्णाम् इति रूपं तत्र ष्टुनाष्टुः इत्यनेन ष्टुत्वं भवति so there is no ष्टुत्व निषेध here because the sutra specifically excludes it from ष्टुत्व निषेध एकः प्रश्नः अत्र पदसंज्ञा कथम् इति बिकास् सुबन्तं तु षण्णाम् इत्येव शश इति प्रातिपदिकं नाम इति प्रत्ययः किन्तु तत्र अन्यदेकं सूत्रमस्ति एतावता अस्माभिः सुप्तिङन्तं पदम् इत्येव पदसंज्ञा अधीता अन्या अपि पदसंज्ञा अस्ति व्याकरणशास्त्रे एतद्वयम् अग्रे सुबन्तप्रकरणे पठामः I have just mentioned this to say that there is padasamnya. Katham atra padasamnya bhavati iti idani mastu sutramasti. Swadishu asarvanamasthane iti sutramasti. Tena atra padasamnya asti. Atayeva jhalam jashonte ityanena jashtvam bhavati. Shad nam. Tataha napadantattoho iti nishedhe prapte. अनाम नवति नगरीणाम इति निषिध्यते ष्टुनाष्टुः इत्यनेनैव ष्टुत्वं भवति see the padanta toranam is not doing anything it is saying there is no ष्टुत्वा except for nam so for nam there is ष्टुत्वा by ष्टुनाष्टुः ततः परम् अग्रिमवर्गे वयम् अनुनासिकसन्धेः नियमं पश्यामः तत्र यरोनुनासिके अनुनासिको वा इति सूत्रं तत्र प्रत्यये भाषायां नित्यम् इति वार्तिकम् अस्ति ततः अनुनासिकसन्धिः भवति डकारस्य नकारस्य ष्टुत्वेन नकारः डकारस्य अनुनासिकसन्धिना नकारः there are two nakaras here the nakara of the second nakara is derived by ष्टुत्वा the first nakara is derived by anunasika sandhi. We will see that later. Anamnavati nagarinam iti vachyam. The Vartika says that the Shututva Nishedha does not apply for three words. Nam, Navati and Nagari. Which means when you have this Nam, Shash Nam, Jalam Jashonte ityanena Dakaraha bhavati.
Now, when there is padante tavarga followed by nakara, it will still get shtutva by shtunashtuhu. And after that, we do the anunasika sandhi, we get shannam. The padasamya here is by a different sutra. For now, you can just assume that this is a pada. Katham padasamya bhavati ityadi agre vayam patishyamah. एवमेव नवति नगरी इत्यस्ति तत्रापि ष्टुत्वनिषेधः न भवति षष् नवतिः षण्णवतिः षण्णवतिः 96 नवतिः इत्युक्ते 90 षष् इत्यस्ति समानप्रक्रिया अत्रापि एवमेव जष्ट्वं भवति ष्टुत्वं भवति अनुनासिकसन्धिः भवति एवं च षण्णवतिः षण्णगर्यः इति रूपं भवति अनाम नवति नगरीणां नाम नवति नगरी एतेषां त्रयाणां शब्दानां विषये ष्टुत्व निषेधः न भवति ष्टुत्वं भवति सो अत्र सर्वत्र नवति इत्यत्र यः णकारः नगर्यः इत्यत्र यः णकारः सः ष्टुत्वेन सम्पन्नः पूर्वतनणकारः अनुनासिकसन्धिना सम्पन्नः सो इदं नपदान्ताट्टोरणाम् इति ष्टुत्वनिषेधविधायकं सूत्रम् इतोपि एकं सूत्रमस्ति अद्य तदपि अहं समापयितुम् इच्छामि बिकास् ऐ वाण्ट् टु कम्प्लीट् द ष्टुत्व तदनन्तरं प्रायः or 15 minutes we can take just the questions because I know that there are many questions. I will try to answer them, but after this toho shi iti agrimam sutram अत्रापि न इति अनुवर्तते ष्टुत्वं न भवति तोः षि ष्टुः न ष्टुत्वं न भवति तवर्गस्य षकारे परे स्पष्टमस्ति तोः इति षष्ठी एकवचनं षि इति सप्तमी एकवचनं तवर्गस्य षकारे परे तवर्गवर्णः अस्ति अग्रे षकारः अस्ति चेत् ष्टुत्वं न भवति सन् षष्ठः इति उदाहरणम् अत्र नकारः तवर्गस्य अग्रे षकारः अस्ति ष्टुनाष्टुः इत्यनेन ष्टुत्वे प्राप्ते तोषि इत्यनेन निषिध्यते यदि निषेधः नास्ति तर्हि नकारस्य णकारे सन् षष्ठः इति रूपं स्यात् तत्तु असाधु भवति So it is not sadhu, san shashthaha ityeva sadhu rupam. Tavargasya shakare pare shtutvam na bhavati. Tatra kim pradarshitam chakrin dhaukase. Tavargasya tavarge pare shtutvam bhavati. Shakare pare shtutvam na bhavati. Evam cha shtutva shtutvayoho ष्टुत्वष्टुत्वयोः संग्रहं पश्यामः चेत् पञ्चसूत्राणि सन्ति we have to take them together स्तोश्चुनाश्चुः ष्टुनाष्टुः नपदान्ताट्टोरणां तोः षि शात् इति पञ्चसूत्राणि स्तोश्चुनाश्चुः इति ष्टुत्वविधायकं सूत्रं सो सकारतवर्गयोः ष्टुत्वं भवति रामश्येते सच्चित् इति उदाहरणं ष्टुनाष्टुः इति ष्टुत्वविधायकं सूत्रं रामषष्ठः रामष्टीकते इति उदाहरणं न पदान्ताट्टोरणाम् इति ष्टुत्वनिषेधः ष्टुत्वं न भवति कदा पदान्ते टवर्गः ततः सकारः तवर्गः वा अस्ति चेत् षट् सन्तः षट् ते सकारस्य तवर्गस्य च ष्टुत्वं न भवति तोः षि तवर्गस्य षकारे परे ष्टुत्वनिषेधः सन् षष्ठः इति शात् परस्य ष्टुत्वनिषेधः प्रश्नः विष्णः नकारस्य ष्टुत्वं न भवति एवं च पञ्चसूत्राणि सन्ति अत्र बहुभिः गतवर्गेऽपि पृष्टम् इदानीमपि पृष्टम् वयं त्रिपाद्यां स्मः पूर्वं विधायकसूत्रमस्ति ततः निषेधसूत्राणि सन्ति असिद्धं भवति वा
इति प्रश्नः। ष्टुत्वं प्रति ष्टुत्वनिषेधः असिद्धः, ष्टुत्वं प्रति ष्टुत्वनिषेधः असिद्धः इति। तत्र उत्सर्गापवादविषये असिद्धत्वं न भवति. By definition, it's pointless. If an apavada sutra is asiddha and therefore it is not allowed to operate, there is no point to its existence, right? So apavada sutram tripadyam utsarga sutrat paschat patitaha chedapi, even if the apavada sutra comes after the utsarga, utsarga sutra drishtya asiddham na bhavati. See, the very definition of an apavada is it is able to overrule the utsarga because it is niravakasha. Niravakashatvam apavadasya bijam. Yasya sutrasya kvapi avakashaha nasti saha utsargam badhate. Evameva yadi ष्टुनाष्टुः इति पूर्वमस्ति, पूर्वं प्रति परं शास्त्रम् असिद्धं चेत् सर्वत्र ष्टुत्वमेव भवति। नपदान्ताट्टोरणाम् इति निषेधः क्वापि प्रवर्तितुं न शक्नोति. So why make the sutra at all if it is asiddha? एवमेव स्तोश्चुनाश्चुः इति पूर्वमस्ति, शात् इति परमस्ति, किन्तु तदा सूत्रमेव व्यर्थं भवति. So any apavada is not asiddha to utsarga. So पूर्वत्रा सिद्धम् इति यद् असिद्धत्वं दृष्टं तस्य असिद्धत्वस्य अपवादः बाधकः भवति. So apavada can always override the पूर्वत्रा सिद्धम्. अपवाद सूत्रं परं चेदपि सिद्धमेव भवति. अतः उत्सर्गापवाद विषये असिद्धत्वं नास्ति. Anywhere you go, say the whole of natva prakarana, if you see, so adau natvam uchyate anantaram natvasya apavadah uchyate sarvam siddham. So that relationship will always overrule actually. So wherever you have the utsarga and apavada, the apavada is not asiddha irrespective of its placement. अतः परमपि अपवादसूत्रम् उत्सर्गसूत्रदृष्ट्या सिद्धमेव. यत्र निषेधः तत्र निषेधः एव भवति, निषेधः यत्र नास्ति तत्र उत्सर्गसूत्रं प्रवर्तते. अभ्यासः गत अभ्याससदृशः एव. So please note, I have changed just one example here. So युधिष्ठिरः, अत्र अन्यत् किमपि अन्यः कश्चित् प्रश्नः आसीत्. I have changed this already even in the uploaded document. So please note this and change it. It was an oversight, the earlier word. Okay. So please replace this. I think there was dharmishthaha or something. So change it to yudhishthiraha. Here the sh is not padanta. Please note. So yudhi iti padam, sthiraha iti vastutah tatra. Yaha yuddhe sthiraha tishtati. He who is firm in battle. Saha yudhishthiraha. So yudhi th ityasti. Tatra adau asya sakarasya shatvam bhavati. So you have yudhi sh th. Idanim shakarah asti tasmat parasya thakarasya shtutvam bhavati. Okay. So don't try to do jashtva there because it is not padanta. The sh is not, yudhish is not a pada, unlike shash. Shash iti padam bhavati, padante shakarasya jalanjashonte iti jashtvam bhavati. Kintu yudhish ityatra shakaraha padante nasti. Yudhi sthiraha vastutah padasya adau asti saha. Okay. So katham jnayate iti na pritchantu tattu abhyasat jnayate. पिश इति धातुः पदान्तं नास्ति. दृश इत्यपि धातुः पदान्ते शकारः नास्ति. So शकारान्तं प्रातिपदिकं चेत् विशिष्य शश इति शब्दः तत्रैव जष्ट्वं भवति.
एतादृशेषु जष्ट्वं न भवति. So as we go on, you will very easily recognize the patterns there. Okay. अस्तु, अत्र वर्गः समाप्तः. ये गन्तुमिच्छन्ति गन्तुमर्हन्ति, किन्तु प्रश्नाः बहवः सन्ति इत्यतः अहं केषाञ्चन प्रश्नानाम् उत्तरं दातुमिच्छामि. सर्वेषां तु न शक्नुयां, बहवः प्रश्नाः सन्ति. यावच्छक्ति ददामि. ह्यस्तन अभ्यासस्य विषये द्वित्राः प्रश्नाः सन्ति. तत्र याच् न इति सत्यम्, अत्रापि याच् इति पदं नास्ति. याच् इति धातुः, न इति प्रत्ययः, अतः अत्र जष्ट्वं न भवति. श्चुनाश्चुः इत्यनेन श्चुत्वे याच्ञा इति नकारस्य न्यकारः भवति. याच् इति धातुः, पदान्तत्वं नास्ति तत्र. एकः प्रश्नः, since जष्ट्वम् is compulsory, why say tu and chu? It will always be the changing to ja? No, not really. It is only in padanta that we have jashtva. When it is apadanta, it is possible to have the other letters which become converted by shtutva. Okay. Or as we saw here, id te, where takara becomes takara, is by shtutva. So we have examples for all letters. So padante ched eva jashtvam bhavati, tatah dakarasya shtutvam shchutvam va bhavati. Yatra padantatvam nasti, tatra anyeshamapi varnanam shtutvam shchutvam cha bhavatyeva. Does jashtvam not happen in sarpish? अत्र एकः प्रश्नः अस्ति. सर्पिष्टमम् इत्यत्र जष्ट्वं न भवति वा इति प्रश्नः. अत्र वस्तुतः सः सकारः, सॉरी, अयं षकारः जष्ट्वं प्रति असिद्धः. तत्र सर्पिस् इति स्थिते षत्वप्रकरणम् अष्टमाध्यायस्य तृतीयपादे अस्ति. The construction of tripadi is very very tight. Okay, so जष्ट्वम् अष्टमाध्यायस्य द्वितीयपादे अस्ति. षत्वम् अत्र वस्तुतः सकारस्य षकारादेशः कृतः. षत्वं तु अष्टमाध्यायस्य तृतीयपादे अस्ति. अतः जष्ट्वं प्रति षकारः असिद्धः अत्र न भवति. Does जष्ट्वं not occur in रामस् चिनोति? न भवति. पूर्वं झलां जशोन्ते इत्यत्रैव उक्तं सकारस्य षकारस्य हकारस्य जष्ट्वं न भवति. सो केवलं मूर्धन्यषकारस्यैव जष्ट्वं भवति. षकारः, सकारः, हकारः एतेषां त्रयाणामपि जष्ट्वं न भवति. तत्र कारणानि सन्ति. सकारस्य जष्ट्वस्य अपवादः ससजुषोरुः इत्यनेन ऋत्वं भवति. षकारस्य षत्वादेशः भवति, हकारस्य ढत्वं भवति. अतः एतेषां त्रयाणां वर्णानां जष्ट्वं न भवति इति इदानीं जानीमः. कुतो न भवति, अन्यानि कानि सूत्राणि सन्ति इति अग्रे ज्ञायते. अस्तु, रोहन् महोदय, प्रश्नः अस्ति वा? Good evening, ma'am. That's what I actually asked about Ramas Chinoti. Some certain words where I felt even in today's this where you have not taken the
Jashtvam in between? Because everywhere you said that initially we have to opt for Jashtvam, then go to the other Padante. Yeah, but only Padanta. Jashtvam, I had explained only at the beginning that Sha, Sa, Ha will not have Jashtva. For other things, we will have Jashtva. And it has to be Padanta. If it is not Padanta, there will be no Jashtva. Okay, ma'am. Thank you. So the last question for the day, Shirashchedaha ityatra kaschit prashnaha asti. So Shirachchedaha iti na bhavati va iti. Tatra Shirachchedaha ityasti. Tatra sakarasya shakaraha bhavati. So Shirashchedaha. तत्र पुनः खरीच इत्यनेन कुर्मः चेदपि खरीच इत्यनेन किमुच्यते खरिपरे झलां चर् भवति तर्हि शकारस्य चर्त्वम् इति चेत् शकारः एव भवति श श स एतेषां चर्त्वं समानं भवति तत्र भेदः न भवति शकारस्य चर्त्वे अपि शकारः एव भवति अतः शिरश्छेदः इत्येव साधुरूपं भवति शिरच्छेदः इति न भवति ओके अत्र समापयामः येनाक्षरसमाम्नायमधिगम्य महेश्वरान् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं